वंदे वंदारु मंदार अमंदानंद संदोह बंधुरम सिंधुराननम अंबम करणंबुजम शुध्यन्ति यद्रजस्पर्शात् सज्जः प्रत्यूह बिंदवः पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतमातरम्। शुभ सायं। अद्यपर्यन्तं मुखपुस्तक माध्यमेन 22 पंडिताः बहून् विषयान् अधिकृत्य भाषणानि कृतवन्तः। अद्य 23 दिनम्। अद्य अहं किरातार्जुनीय महाकाव्यम् अधिकृत्य किञ्चित् भाषणं करोमि। किरातस्य अर्जुनस्य मध्ये एक जातं संघटन लिखितं महाकाव्यं किरातार्जुनीय। महाकाव्यानि वदन्ति, तेषु अन्यतमं काव्यम् एतत्। एतस्य काव्यस्य रचयिता अस्ति भारवी महाकविः। भारविः इत्युक्ते भाषा भारविः। रविसदृश कीर्तिमान् इत्यर्थः। भारविः एकमेव काव्यं लिखितवान् इति प्रसिद्धिः किरातार्जुनीयम् इति। स्वस्य विषयं किमपि तेन नोक्तं, तथापि कैश्चित् आधारैः सः सप्तमशताब्देः अनन्तरकालीनः इति ज्ञातुं वयं शक्नुमः। एवं अचलपुरी इति एका पुरी अस्ति। तत्र नारायणस्वामी इति कश्चन महोदयः निवसति स्म। तस्य पुत्रः दामोदरः। दामोदरः एव भारवी इति नाम प्राप्तवान् इति काचित् प्रसिद्धिः अस्ति। किन्तु एषः दामोदरः दण्डिमहाकवेः प्रपितामहः इति अवधसुन्दरी कथायाः आरम्भविषये दण्डिः स्वयं वदति। एषः दामोदरः चालुक्य विष्णुवर्धनस्य आस्थाने आसीदिति, अतः सः दाक्षिणात्यः इति इतिहासकाराणां वचनम्। एवं भारवीमधिकृत्य कथाः बहु सन्ति। वयं कल्पितकथासु न गच्छामः, तथापि भारविः 16तमे वर्षे एव महान् पण्डितः आसीदिति, राजास्थाने गण्डपेण्डेर सम्माननमपि सः प्राप्तवान्। अतः सर्वे तस्य प्रशंसां कुर्वन्तः सन्ति इति। एकः पिता एव तस्य प्रशंसां न करोति स्म इत्यादि। अतः पिता मम प्रसिद्धेः नाशकः इति चिन्तयन् तं मारयितुम् इच्छति स्म भारविः। परस्परभाषणसन्दर्भे एषः ज्ञातवान् पित्रा पुत्रस्य सम्माननं न करणीयम् इत्यादि। सः मम दण्डनं विदधातु इति यदा पितरं प्रार्थितवान् तदा पिता अनन्तरं एतादृशकथा तु दीर्घा भवति, अतः कल्पितकथा इति कारणतः त्यजामः। किन्तु कल्पितकथाः बहवः सन्ति। किन्तु भारविः शिवभक्तः इति कथाद्वारा वयं ज्ञातुं शक्नुमः। तत्र बहुविधप्रशंसां स्तुतिमपि करोति इति कारणतः सः शिवभक्तः इति पण्डितानां निश्चयः। एवं भारवेः प्रशंसाविषये ऐहोल शासनमिति एकं शासनमस्ति।
जैनानां शासनं तत् रविकीर्तिः इति महोदयम् अधिकृत्य निर्मितं शासनं। तत्र 6-7 श्लोकाः भवन्ति। तेषु एकः श्लोकः अस्ति, येनायोजिनवेश्म विवेकिना जिनवेश्म सविजयतां रविकीर्तिः कविताश्रित कालिदास भारविकीर्तिः। सः रविकीर्तिः विजयतां। रविकीर्तिः इति जैन पंडितः कविः राजा च। सः एकैकविषये एकैकेन तुल्यः सः। अतः कविता विषये कालिदाससदृश कीर्तिमान् भारविसदृश कीर्तिमान् इति तत्र कविता आश्रित कालिदास भारविकीर्तिः इति प्रशंसा दत्ता। अतः कालिदासस्य कीर्तिः यावती अस्ति तावतीं कीर्तिं भारविः अपि तस्मिन् काले एव प्राप्तवान् इति। अतः कालिदास भारविकीर्त्योः समानता एतेन श्लोकेन ज्ञायते। एवं भारवेः प्रशंसा विषये अन्यः एकः विषयः अस्ति। कालिदासः दीपशिखा कालिदासः इति नाम प्राप्तवान्। संचारिणी दीपशिखेव रात्रौ यं यं व्यतीयाय पतिं वरास नरेन्द्रमार्गाट्टैव प्रपेदे विवर्णभावं सस भूमिपालः। रघुवंशे इन्दुमत्याः स्वयंवरः प्रचलति। तस्मिन् सन्दर्भे राज्ञां पतिः आसीत्। तेषां राज्ञां पुरतः इन्दुमती स्वसख्या सुनन्दया सह गच्छति। सा इन्दुमती यस्य राज्ञः पुरतः आगच्छति सः तस्य मुखं प्रकाशते, विकसति। पार्श्वे स्थिता इन्दुमत्याः पार्श्वे स्थिता सुनन्दा तस्य राज्ञः प्रशंसां करोति। त्वं शृणोति। इन्दुमती मौनम् अन्यराज्ञः पुरतः गच्छति। यस्य राज्ञः पुरतः सा आसीत् तस्य राज्ञः मुखं विकसति, यम् अतिक्रम्य गच्छति तस्य मुखं म्लानं भवति, विवरणं भवति। तत्र एकम् उदाहरणं कालिदासः। संचारिणी दीपशिखे। रात्रिसमये राजमार्गे का दीपशिखा गच्छति इति चिन्तयन्तु। रात्रिसमयः तेषु तस्मिन् काले तस्मिन् समये दीपशिखा गच्छति। सा दीपशिखा यस्य भवनस्य पुरतः भवति तया कान्त्या प्रकाशते। एतदधिकृत्य अतिक्रम्य गच्छति तदा तद्भवनं म्लानं भवति, अन्धकारे लीनं भवति। एतादृश उपमानं कल्पितवान् कालिदासः। तेन उपमानेन आनन्दिताः पण्डिताः विमर्शकाश्च तस्य दीपशिखा कालिदासः इति नाम दत्तवन्तः। एतादृशमेव घण्टामाघः इति एवं भारवेः अपि आतपत्रभारविः इति नाम अस्ति। उत्फुल्लस्थलनलिनी वनादमुष्मादुद्भूतः सरसिजसम्भवः परागः वात्याभिर्वियति विवर्तितः समन्तादाधत्ते कनकमयातपत्रलक्ष्मीम्। अर्जुनः हिमवत्पर्वतं प्रति गच्छति। बहुविध शरदृतुशोभा इत्यादिकानां वर्णनं भवति। अनन्तरं मार्गे किञ्चित् वनमस्ति। स्थलनलिनीनां वनं, भूपद्मानां वनं। वनमित्युक्ते महद्भवति। तत्र वात्याः प्रसरन्ति। पद्मानाम् उपरि परागः भवति। सः परागः वात्याभिः उपरि नीतः। वात्या इत्युक्ते चक्रवातः भ्रमति।
तथा परागः अपि भ्रमति। तथा भ्रमणेन आतपत्ररूपं प्राप्नोत्। तत् यदा पश्यामः तत् आतपत्रं कनकमय आतपत्रमिव, तस्य वर्णमपि वर्णयति। कनकमय आतपत्रमिव, स्वर्णातपत्रमिव। एतादृश भावना एव अत्यन्त विस्मापकमासीत् विमर्शकानाम्। अतः भारवेः नाम आतपत्रभारविः इति कल्पितवन्तः। तथा एतादृश प्रशंसां प्राप्तवान् भारविः शैल्याः विषये किञ्चित् काठिन्यमेव ऊढवान्। नारिकेलफलसंयुतं तस्य वचः। नारिकेलफलपाकः अवगमने बहु कष्टं भवति। चक्रवर्ती मल्लिनाथसूरिमहोदयः तस्य विवरणं कुर्वन् वदति, नारिकेलफलसंयुतं वचो भारवेः सपदि तद्विभज्यते स्वादयन्तु रसगर्भनिर्मस्य रसिकाय धेप्सितम् इति। भारवेः वचः नारिकेलफलसंयुतं। तर्हि नारिकेलस्य रुचिं कथं प्राप्नुमः वयं? तस्य भञ्जनेन, नारिकेलस्य भञ्जनं कृत्वा अन्तस्थं रसं प्राप्तुं वयं शक्नुमः, रुचिं प्राप्तुं शक्नुमः। तथैव मल्लिनाथसूरिः वदति, तादृशवचः भञ्जनम् अहं कुर्वन् अस्मि, अतः स्वादयन्तु रसगर्भनिर्भरं सारम् इति सः वदति। पुनः अन्यदेकमपि श्लोकं तत्रैव व्याख्यानस्य आरम्भे लिखितवान्। अहं लिखन्नस्मि इति वदन् सः वदति, नानानिबन्धविषमैकपदैर्नितान्तं सशङ्कचङ्क्रमणखिन्नधियामशङ्कं कर्तुं प्रवेशमिह भारविकाव्यबन्धे घण्टापथं कमपि नूतनिष्ये। भारवेः रचनायां नानापदनिबन्धाः सन्ति। तेषाम् अन्तः गत्वा ततः बहिरागन्तुं बहु कष्टम् अनुभवन्तः सन्ति जनाः। कारणं बहुविधसन्देहाः। अनेकैः सन्देहैः तत्रैव भ्रमन्तः आसन् जनाः। तेषां कृते मार्गं कुर्वन्नस्मि अहं, राजमार्गं कुर्वन्नस्मि। घण्टापथः नाम राजमार्गः। घण्टापथं कुर्वन् नूतनम् आतनिष्ये इति वदति। राजमार्गं कुर्वन्नस्मि, स्वेच्छया इदानीं यथेच्छया विहरन्तु इति प्रतिज्ञां करोति मल्लिनाथसूरिः। तादृशशैली भारवेः अत्यन्तगभीरा, प्रसन्नगम्भीरपदा इति स एव वदति। स्वस्य भाषामधिकृत्य स्वयं वदति भारविः क्वचित् स्वेन निर्मितैः पात्रैः वाचयति। एकम् उदाहरणं पश्यामः। आरम्भे एव प्रथमसर्गे एव प्रायः तृतीयश्लोकः। तत्र वदति, द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामधिगम्य भूभृतः ससौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थामिति वाचमाददे। वनेचरः कीदृशीं भाषां प्रयुक्तवान् इति भारविः वदति। ससौष्ठव औदार्यविशेषशालिनी। वनेचरस्य भाषा सौष्ठव औदार्यविशेषशालिनी। किमर्थमित्युक्ते विनिश्चितार्थाः भावाः पूर्वमेव निश्चिताः। किं वक्तव्यमिति विषयः निश्चितः। तत्र कीदृशपदप्रयोगः करणीयः, तेन पदप्रयोगेण कीदृशः अर्थः प्राप्नुयात् इत्यादि चिन्तयित्वा सः शब्दसौष्ठवम् अर्थगाम्भीर्यम् अर्थगौरवं यथा भवति तादृशपदानां प्रयोगं कृतवान्। शब्दसौष्ठवम् इत्युक्ते एकं शब्दं लिखिते
काव्ये एकं शब्दं निष्कास्य अन्यपदं तत्र प्रयोक्तुं वयं प्रयत्नं कुर्मः चेत् न सङ्गच्छते, न शक्यते। तादृशपदप्रयोगं वदन्ति शब्दसौष्ठवमिति। एवम् अर्थगौरवम् इति वयं जानीमः। पदस्य कः अर्थः स्वीकरणीयः इति पूर्वमेव जानीमश्चेदेव वयं स्वीकर्तुं शक्नुमः, नो चेत् न शक्यते। तत्रत्य स्थितिमनुगृह्य तादृशभावः स्वीकरणीयः। पदप्रयोगं कृतवान् वनेचरः। वनेचरः कृतवान् वा भारविना वा? भारविना निर्मितः वनेचरः उक्तवान्। अतः वाक्य तादृश भाषाशैली भारवेः। अतः तस्य भाषायां शब्दसौष्ठवं भवति, अर्धगौरवमपि भवति। एवं द्वितीयसर्गस्य आरम्भे प्रथमसर्गान्ते द्रौपद्याः वचनानि समाप्तानि भवन्ति। अनन्तरं तेषां वचनानां प्रशंसां करोति भीमः। प्रशंसां कुर्वन् सः वदति, इयं रुच्यतां रुचिरार्धा भवति। एषा वाक् रुचिरार्धा, योग्यैः अर्थैः उक्ता, स्वीकरणीयैः अर्थैः युक्ता इत्यादि वदति। द्रौपद्या केन वाचित विषयः? भारविना। अतः भारवेः भाषायाः भावः रुचिरार्थः भवति। एवमेव द्वितीयसर्गे एव भीमसेनः यथेच्छं स्वीयवचनानि वदति। सर्वं शृणोति युधिष्ठिरः मौनं शान्ततया श्रुत्वा। अन्ते स्फुटता न पदैरपाकृता न च न स्वीकृतमर्धगौरवं रचिता पृथगर्धता गिरां न च सामर्थ्यमपोहितं क्वचित् इति भीमसेनस्य भाषायाः प्रशंसां करोति। सः वदति, स्फुटता न पदैरपाकृता, भवता प्रयुक्तानां पदानां मध्ये यापि न त्यक्ता, अत्यन्तस्पष्टपदानां प्रयोगं भवान् कृतवान् अस्ति। एवमेव न च न स्वीकृतमर्धगौरवम्, अत्रैव अर्धगौरवं दृश्यते। अर्धगौरवं न स्वीकृतमिति नास्ति। तस्य भावः सर्वत्र अर्धगौरवं स्वीकृतं। भवता उक्तेषु वचनेषु सर्वत्र अर्धगौरवमस्ति। लक्षणद्वयमस्ति इदानीम्। एकं तु पदानां स्पष्टता, द्वितीयम् अर्धगौरवं, तृतीयं रचिता पृथग गिरां वाचां पृथगर्थता, विविचिता पूर्वमेव निर्मिता अस्ति। पुनरुक्तिः कुत्रापि नास्ति। उदाहरणं वदामि। रामः गृहं गच्छति, गच्छति गृहं रामः, गृहं गच्छति राम, एतादृशपरिवर्तनं पुनरुक्तिः, एतादृशपुनरुक्तिः नास्ति। अन्यदपि न च सामर्थ्यमपोहितं क्वचित्, भाषायाः सामर्थ्यं कुत्रापि न त्यक्तम्। इत्युक्ते पदप्रयोगसन्दर्भे रामेण निरमायि, रामेण अबोधि इत्यादि प्रयोगः करणीयः। रामः अबोधि, सन्दर्भानुगुणम् एतादृशं न शक्यते। एतद् सामर्थ्यरहितवाक्यानि भवन्ति। रामः गच्छन्, समाप्तवाक्यम्। असमाप्तवाक्यं स्वीकृत्य समाप्तमिति वदति चेत् सामर्थ्यरहितमिति। तादृशपदानां प्रयोगः कुत्रापि न कृतः भवता इति भीमसेनस्य प्रशंसां करोति। तत्रैव तथैव प्रायः 14 सर्गे चिन्तयामि, वदति सर्वेषां भाषा कथं भवेत्, कोऽपि वा जनः भवतु, भाषा कथं भवेत् इत्युक्ते विविक्तवर्ण सुखश्रुतिः प्रसादयन्ती हृदयान्यपि द्विषां। विविक्तवर्ण आभरण, भाषायां वर्णाः अक्षराणि विविक्तानि भवेयुः, स्पष्टानि भवेयुः। किमपि इत्यादिकं न वक्तव्यम्, अत्यन्तस्पष्टता भवेत्। एव आभरणानि सरस्वत्याः तथा विविक्तवर्ण आभरणा भाषा भवेत्। एवं सुख
सुखेन वयं श्रोतुं शक्नुमः, कुत्रापि कष्टं नास्ति, तथा श्रोतव्यं। तादृशशक्तिः भाषायां भवेत्। एवं द्विषां हृदयान्यपि प्रसादयन्ति, शत्रूणां हृदयान्यपि आकर्षति। शत्रूणां हृदयान्यपि आकर्षति चेत् शत्रुत्वं कुत्र भवति? अतः तादृश भाषा भवेत्। विशिष्य भाषा प्रसन्न गंभीरपदा भवेत्। प्रसन्न गंभीरपदा सरस्वती। सरस्वती भाषा प्रसन्न गंभीरपदा, प्रसन्नानि पदानि भवेयुः, प्रसन्नानि वाक्यानि भवेयुः, तत्र पदानां मध्ये गंभीरता अपि भवेत्, तथा प्रयोक्तव्या भाषा। किन्तु एतादृशी भाषा सर्वे भवति। प्रवर्तते नाकृतपुण्यकर्मणाम्, अकृतपुण्यकर्मणां कृते एषा भाषा न भवति। ये पुण्यकार्याणि कुर्वन्ति तेषामेव भाषा एतादृशी भवति। शत्रूणां हृदयावर्जनं करणीयम् इत्युक्ते अत्यन्तकष्टाय। पुण्यकर्मणामेव एतादृशी भाषा भवति। भाषायाः विषये वदति। एवं युद्धसन्दर्भः यदा आगच्छति सर्वे शैली भवति। तावत्पर्यन्तम् एकया शैल्या काव्यं लिखन्ति, तत्र लेखने परिवर्तनं कुर्वन्ति। लोकेपि युद्धे एकस्य युद्धं, द्वयोः द्वन्द्वयुद्धं, बहूनां समूहयुद्धं, व्यूहयुद्धम् इत्यादिकं कल्पयन्ति युद्धनिपुणाः। तथैव एतेपि एकाक्षरश्लोकं, द्व्यक्षरश्लोकं, गोमूत्रिकाबन्धं, पद्मबन्धं, चक्रबन्धम् एतादृश बहुविध परिवर्तनानि कुर्वन्ति। एवं बहुविध लाटानुप्रासाः, बहुविध यमकानि, एकपङ्क्ति यमकं, पङ्क्तिद्वय यमकं, महायमकम् इत्यादि। तत्र रचनायामपि एते व्यूहादिकं पालयन्ति इति भासते। तथा एतस्यापि एकः प्रसिद्धः श्लोकः अस्ति, एकाक्षरश्लोकः। ननु ननुन्नो नुन्नो नो नाना नाना नना ननु नुन्नो नुन्नो ननुन्नेनो ननेना नुन्न नुन्ननुतु। पञ्चदश सर्गे अर्जुनस्य किरातानाम् इत्युक्ते प्रभसगणानां युद्धं भवति। युद्धसमये तेषां नायकः अस्ति कार्तिकेयः, सेनानायकः। सः युद्धे पलायनं कुर्वतः सैनिकान् उद्दिश्य कार्तिकेयः वदति, भवन्तः पराजिताः इति भावयन्तः धावन्ति, भवतां मूर्खता एषा। स्वामी यावत् पर्यन्तं पराजयं न पर्यन्तं भवन्तः पराजिताः न। विशिष्य भवन्तः अल्पेन मानवेन पराजिताः इति चिन्तयन्तः सन्ति। एतादृशचिन्तनं येषाम् अस्ति ते दोषं कुर्वन्ति। सर्वे दोषिणः, साधारणदोषिणः असाधारणदोषिणः भवन्तः इति निन्दयित्वा तान् प्रेरयति। तत्र श्लोकः एषः। एवमेव पञ्चदशसर्गस्य अन्तिमे महायमकं विकासमेयुर्जगतीशमार्गणाः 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 इति पङ्क्तिचतुष्टयेपि विकासमेयुर्जगतीशमार्गणाः इत्येव पदप्रयोगं करोति। जगति ईशमार्गणाः, ईशः अर्जुनः क्षत्रियः, तस्य मार्गणाः बाणाः विकासमेयुः, विशेषां कान्तिं प्राप्नुयुः इति। द्वितीयपङ्क्तौ विकासमायुः जगति ईशमार्गणाः, ईशस्य मार्गणाः बाणाः विकासं, विगतां कान्तिं प्राप्नुयुः इत्युक्ते तस्य बाण। तृतीये विकासमयुर्जगतीशमार्गणाः, तृतीये मार्गणाः इत्युक्ते प्रमथगणाः, जगतीशमार्गणाः तेषां प्रमथगणाः
विकासमेयुः आश्चर्यं प्राप्नुयुः। अरे साधारण मानवः एषः किरातरूपेण ईश्वरेण सह एतादृशं युद्धं करोति इति आश्चर्यं प्राप्नुयुः। चतुर्थे विकासमेयुर्जगतीशमार्गणाः। जगति ईशमार्गणाः, ईशस्य मार्गणं मुनयः ऋषयः इत्यादयः। तेषाम् आश्चर्यम् अभवत्, आनन्दः अपि अभवत्। एतादृश महान् वीरः लोके दृश्यते इति। अतः एतादृश पदप्रयोगं कृतवान् भारविः। भाषा एवं भवेत्, एवं भवति इति उक्तवान् भारविः। स्वस्य काव्ये एतादृश पदप्रयोगस्य, एतादृश भाषायाः परिचयं न करोति वा? तत्र एतादृश भाषाप्रयोगे जागरूकः न भवति वा? अवश्यं भवति। तस्य भाषा एतादृशी एव, शब्दसौष्ठवेन युक्ता, अर्धगौरवेण युक्ता भाषा भारवेः। एतस्मिन् काव्ये नेता मध्यमपाण्डवो भगवतो नारायणस्यांशजः तस्योत्कर्षकृते त्ववर्ण्यततरां दिव्यः किरातः पुनः शृङ्गारादिरसोऽङ्गमत्र विजयी वीरप्रधानो रसः शैलाद्यानि च वर्णितानि बहुशो दिव्य। काव्यस्य सर्वदा चिन्तने वस्तु नेता रसः कः इत्यादि चिन्तनं भवेदेव। तादृशस्य किञ्चित् कथा विषयं चिन्तयामः। किरातार्जुनीयं नाम किरातस्य अर्जुनस्य मध्ये प्रवृत्तम् एक सङ्घटनम् अधिकृत्य लिखितं काव्यमिति वयं पूर्वमेव चिन्तितवन्तः। काव्ये 18 सर्गाः भवन्ति। काव्यस्य आरम्भं करोति श्रीपदेन। मङ्गलादीनि मङ्गलमध्यानि मङ्गलान्तानि काव्यानि प्रवर्तन्ते इति वचनमस्ति। मङ्गलप्रदं पदमिति कृत्वा श्री इति प्रयोगस्य आरम्भं करोति। श्रियः कुरूणामधिपस्य पालं प्रजासु वृत्तिं यमयुङ्क्तवेदितुं सवर्णिलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः। युधिष्ठिरः मायाद्यूते पराजितः द्वैतवनं प्राप्तवान् द्रौपद्या अनुजैः सह। तत्र द्वैतवने वासं करोति। केषाञ्चन वर्णाः तस्य मनसि एकं चिन्तनमागतं, दुर्योधनस्य परिपालनं कथं। तदनुगुणं सः कथं ज्ञातुं शक्यते? स्वयं गन्तुं न शक्यते, सोदरान् प्रेषयितुं न शक्यते नियमानुगुणम्। अतः तत्र स्वीकृत्य तस्य कृते किञ्चित् शिक्षणमपि दत्त्वा दुर्योधनस्य परिपालनपद्धतिं जानातु इति प्रेषितवान्। सः वनेचरः गत्वा तत्सर्वं ज्ञात्वा परिपालनापद्धतिं ज्ञात्वा प्रत्यागत्य धर्मराजम् एकान्ते मिलितवान् रहसि। किन्तु अस्ति युधिष्ठिरः दुर्योधनस्य परिपालनं सम्यक् नास्ति इति चिन्तयित्वा मां प्रेषितवान्। किन्तु परिपालनम् उत्तममस्ति, इदानीम् एतं प्रति कथं वक्तव्यम्? अतः युधिष्ठिरस्य मनः स्वस्य वाक्यानां प्रति परिवर्तनं प्राप्नुयात् इति चिन्तयित्वा सः आरम्भे वदति, क्रियासु युक्तैर्नृपचार प्रभवोऽनुजीविभिः अतोर्हसि क्षन्तुमसाधु साधुवाहितं मनोहारि च दुर्लभं वचः। स्वामिन्, लोके हितं मनोहारि वचः दुर्लभम्। कानिचन वाक्यानि हितकराणि भवन्ति, कानिचन वाक्यानि मनोहराणि भवन्ति। द्वयमपि एकत्र योजयितुं किञ्चित् कष्टमेव। अतः मम वचनेषु अपि भवेत्, अतः कृपया क्षाम्यतु। वयं तु भवतः चक्षुंषि इव, अतः अहं तु चारः, भवन्तः चारचक्षुषः। अतः भवतां वञ्चनां वयं न कुर्मः। वयमेव वञ्चनां कुर्मः चेत्
अस्माकं वञ्चनां वयं कृतवन्तः इव। अतः वचनेषु सत्यमेव भवति। सत्यं यद्वदामि तत्र सर्वं साधु भवेदिति भवतः चिन्तनानुगुणं भवेदिति कृपया अतः अस्मान् क्षाम्यतु। अतोऽर्हसि क्षन्तुं, प्रथमेव वदामि क्षन्तुमर्हसि। दुर्योधनस्य परिपालना पद्धतिः उत्तमा अस्ति। सः चतुर्विधः उपायान् सामदानभेददण्डोपायानं प्रयोगं करोति, नीतिशास्त्रानुगुणं परिपालनं करोति, प्रभु अमात्य मंत्रादि शक्तीनाम् उपयोगं करोति, तथैव कृषकाणां यद् आवश्यकं सस्यवर्धकानां यद् आवश्यकं तत्सर्वं कल्पयन् अस्ति। राज्ञः सर्वेपि तस्य परिपालने लीनाः। प्रलीनभूपालमपि आयति, भूपालाः सर्वे प्रलीनाः तस्य राज्ये लीनाः। स्थिर आयति, तस्य आयः अपि स्थिरमस्ति, प्रतिवर्षम् एतावदायः आगच्छति इति स्थिरमस्ति। भुवः प्राग्वारिधितः पश्चिमवारिधिपर्यन्तः पश्चिमसमुद्रपर्यन्तं परिपालयन् अस्ति। तथापि सचिन्तयत्येव भियस्त्वदेष्यतीः, त्वत्कारणतः भविष्यमाण भीतिः सः इदानीमेव अनुभवन् अस्ति। अहो दुरन्ता बलवद्विरोधिता, बलवतां विरोधिता कीदृशी एतावत् कष्टं कल्पयति इत्यादिकम्। अन्ते वदति परिपालना पद्धति सम्यगस्ति इत्यस्य अर्थः सः भवतः वञ्चनां कुर्वन् अस्ति इति। अतः तदाशु कर्तुं त्वयि जिह्वमुज्यते, विधीयतां तत्र विधेयमुत्तरं, परप्रणीतानि वचांसि चिन्वतां अदृशां गिरः। अतः तव विषये जिह्वम् उज्यते, कञ्चनां कर्तुं सिद्धः भवति। तस्मै शत्रवे यत् उत्तरं योग्यं विधेयं तत् आशु झटिति आरम्भं करोतु, नो चेत् कष्टम् अनुभविष्यति। गूढचर्यापर्यन्तं बहु विषयान् उक्तवान् भवान्, किं सूचनामपि ददातु इति कृपया मा वदतु। किमर्थमित्युक्ते परप्रणीतानि वचांसि चिन्वताम्। इतरजनाः यानि यानि वचनानि ते भाषन्ते तेषां वचनानि स्वीकृत्य तत्र सारं वयं स्वीकुर्मः, तदेव आगत्य भवतः पुरतः वदिष्यामः। अतः अस्माकं वाचः प्रवृत्तिसाराः भवन्ति। प्रवृत्तिः इत्युक्ते वार्तासाराः भवन्ति। अतः वार्ता एवमेव दातुं शक्नुमः, सूचनादिकं तु दातुं तावती शक्तिः अस्माकं न भवति इत्यादिकम् उक्त्वा ततः किञ्चित् सम्माननं प्राप्य गतवान्। तदा धर्मराजः द्रौपद्याः वासस्थानं गत्वा चतुरः सोदरान् तत्रैव आहूय वनेचरेण उक्तानि सर्वाणि वाक्यानि उक्तवान्। सर्वं श्रुत्वा प्रथमं द्रौपद्याः एतादृशः अभवत्, सा कोपेन ज्वलिता, असाधारणकोपः। कारणं शत्रूणां सौभाग्यं, स्वेषाम् एतादृशी स्थितिः। एतद्वयं चिन्तयित्वा सा पतिना कोपवर्धकानि वाक्यानि, शत्रुनाशनाय उपयोग्यानि वाक्यानि सा नृपस्य मन्युव्यवसाय दीपिनीः, कोपवर्धकानि तादृशवाक्यानि उक्तवती। सा वदति, यद्यपि अहं महिला अस्मि, राजनीतिविषयः न वक्तव्यः इत्यादिकं जानामि, तथापि वक्तुं व्यवसाययन्ति मां निरस्तनारी समया दुष्ट आधयः सन्ति। मानसिककष्टं यदस्ति तत् निरस्तनारी समयाः। अहं नारी, एतेषां पुरतः न वक्तव्यम् इत्यादि नियमं नाशयति। अतः तादृश बाधया अहं यदा वदन्ती अस्मि। भवान् धर्मराजं वदति, भवान् पश्यतु,
खाण्डवप्रस्थे यदा वयम् आस्म, इन्द्रप्रस्थे यदा आस्म, भीष्मः भीमः क्षम्यतां भीमः महारथेषु स्वेच्छया विहरन् इदानीं कथमस्ति? धूलिधूसरितः अटन् अस्ति। एवम् अर्जुनः उत्तरकुरुभूमिः जित्वा अपारां धनसम्पदम् आनीतवान्। इदानीं पश्यतु, वल्कलं धृत्वा अटति। नकुलसहदेवौ तौ कथं स्तः? विकीर्णकेशाः अटन्ति अरण्ये। मम कोपः एते एवम् अटन्ति इति न, तादृशजनान् दृष्ट्वा अपि भवतः कोपः न वर्धते इति मम कोपः अस्ति। भवान् यत् चिन्तयति आगामिकाले दुर्योधनः राज्यम् इत्यादिकं ददाति इति, न दास्यति। दैवकारणतः एतादृश अहं बाधामेव अनुभवामि, किन्तु शत्रूणां कारणतः आगतम् एतत् कष्टम्। अतः कोपः भवता प्राप्तव्यः एव। तथापि भवान् नयनेव समय प्रशान्ततया भवितव्यम् इत्यादिकं चिन्तयति चेत्, क्षमा एव योग्या इति चिन्तयति चेत्, विहाय लक्ष्मीपतिलक्ष्मणं जटाधरः सञ्जुहिधीह पावकम्। युद्धयोग्यं वस्तु सर्वं त्यक्त्वा, अत्र मुनयः प्रातः सायमपि होमादिकं कुर्वन्ति, भवानपि तैः सह गत्वा उपविश्य यज्ञादिकं करोतु। वयं किं कुर्मः? भवतः अनुयायिनः वयमपि तदेव कुर्मः इत्यादि वचनानि बाधया उक्तवते। एतेन प्रथमसर्गः समाप्तः भवति। द्वितीयसर्गे द्रौपद्याः भीमः अत्यन्तम् आनन्देन एतस्याः वचनानि रुचिरार्थानि सन्ति। तादृश वचनानि भवतापि स्वीकरणीयानि सन्ति। एषा यथा उक्तवती तेन ममापि कोपः वर्धितः अस्ति। अतः भवान् चिन्तयति अचिरे एव काले दुर्योधनः अरण्यवासः, एकवर्षस्य अज्ञातवासः इत्यादि समाप्त्यनन्तरं दास्यति इति। सः न दास्यति। कदा पराक्रमस्य किं प्रयोजनम्? अतः वयं नियमभङ्गं करिष्यामः। इदानीं प्रायः 7-8 वर्षाणि अतीतानि। इदानीमेव तेन सह युद्धं कर्तुं गच्छामः। नियमस्य पालनं न कुर्मः किं भवति इत्यादिकम् उक्तवान्। एतत् सर्वं मौनेन प्रशान्ततया श्रुतवान् युधिष्ठिरः। उत्तमानां लक्षणम् एतद् भवति। अन्येषां वचनं प्रथमं सर्वं शृण्वन्ति, अनन्तरं स्वेन वक्तव्यानि वचनानि वदन्ति। एषः अन्ते भीमस्य वचनानां प्रशंसां करोति। पूर्वमुक्तवान् स्फुटता न पदैरपाकृता इत्यादि। भवतः भाषणम् अत्यन्तम् उत्तममस्ति, तथापि अधीतन क्रियामविवेकः परमापदां पदं वृणते हि विमृश्यकारिणं गुणलुब्धाः स्वयमेव सम्पदः। भवतः भाषणम् उत्तममस्ति, किन्तु सहसा कार्यं न विदधिता। हठात् अनालोच्य कार्यं न करणीयं। यत्किमपि करोतु प्रथमम् आलोचयतु, चिन्तयतु, अनन्तरं करोतु। कारणं कः इत्युक्ते अनालोचनमिति यदस्ति तत् कष्टानाम् आपदां महत् कारणं तदेव अनालोचनमेव। विशिष्य राज्ञां विषये गुणसंलुब्धाः यः शान्ततया चिन्तयति तं प्रति गच्छन्ति। विमृश्य कार्यं कुर्मः। अतः समयपालनं प्रतीक्षा करणीया एव इत्यादिकम् उक्तवान् युधिष्ठिरः। वचनस्य समाप्तिसमये एव व्यासमहर्षिः तत्र आगतवान्। तद् प्रत्युत्थाय आसनादिकं दत्तवन्तः। एतेन द्वितीयसर्गस्य समाप्तिः भवति। तृतीयसर्गते आगतं व्यासमहर्षिं सर्वे नमस्कारः उक्तवान्। भवतां दर्शनमेव अस्माकं शुभं कल्पयति।
तथापि भवतः आगमनस्य किमपि प्रयोजनं भवति, भवतः कृते प्रयोजनं न भवति, अस्माकं कृते किमपि प्रयोजनं भवति, अस्माकं किमपि उपदेशं दातुम् आगतवान् भवान्, कृपया आगतस्य कार्ये प्रार्थयतु। तदा व्यासः वयं तु मुक्तिभाजः वीतस्पृहाः, अस्माकं तु सर्वेषाम् उपरि एकविधा एव भावना भवति, सर्वेषाम् उपरि एकविधमेव गौरवं भवति, किन्तु भवतां विषये वीतस्पृहाणामपि मुक्तिभाजां भवन्ति भव्येषु हि पक्षपाताः, भवन्तः भव्याः, भवादृशेषु अस्माकं पक्षपातः अवश्यं भवति। अतः किञ्चित् उपदेष्टुम् आगतवान्। भवन्तः चिन्तयन्ति शत्रवः भवताम् अपकारं कृतवन्तः इति, नैव। शत्रुभिः कृतेन कार्येण शत्रूणां दुर्गुणाः ज्ञाताः लोकेन, भवतां सुजनता अपि ज्ञाता लोकेन। इति कारणतः लोके भवताम् उपरि सहानुभूतिः अस्ति। कदाचित् चिन्तयेयुः 13 वर्षाणाम् अनन्तरं दास्यति इति, न ददाति, अतः युद्धम् अनिवार्यं भवति। युद्धे कस्य जयः भवति? यः बलवान् तस्य जयः भवति। भवन्तः चिन्तयन्ति भवन्तः बलवन्तः एव, किन्तु तत्रापि द्रोणादि महाबलवन्तः सन्ति, भवतां गुरवः। करणीयं चेत् अवश्यं शक्तिः अर्जनीया, अस्त्रशक्तिः अर्जितव्या, तदर्थं तपः करणीयम्। तपः कर्तुं योग्यः अस्ति अर्जुनः, अतः अर्जुनः किञ्चित् मन्त्रशक्तिं दत्त्वा गच्छामि इति आगतवान्। एतां मन्त्रशक्तिं स्वीकृत्य अर्जुनः हिमालयं गत्वा तत्र तपः करोतु, कश्चन यक्षः आगमिष्यति, सः अर्जुनं नेष्यति, तेन सह गत्वा सः यत्र स्थलं दर्शयति तत्र तपः करोतु इत्युक्त्वा व्यासः गतवान्। गमनसमये अर्जुनं पुरतः उपवेश्य, तस्य पुरतः उपविश्य मन्त्रशक्तिं दत्तवान्, मनसा एव दत्तवान्। मनसा अर्जुनं प्रति एकं दिव्य गच्छति इतिवत् भाति स्म। तथा अर्जुनः मन्त्रशक्तिं प्राप्य तत्र आगतेन परिस्थितवान्। सोदराः अर्जुनस्य वियोगम् असहमानाः किञ्चित् बाधाम् अनुभूतवन्तः, तथापि अर्जुनः सफलीभविष्यति इति आशया तेषां दुःखं गतं, किन्तु द्रौपदी अत्यन्तं दुःखिता। सा अन्ते वदति अर्जुनं प्रति, प्रत्यागतं त्वस्मि कृतस्तनोपपीडं परिरर्धुकामा इत्यादिकं वदति, तस्य लोभं दर्शयति। अनन्तरं तस्य कोपवर्धकानि कानिचन वाक्यानि अपि उक्त्वा तं प्रेषयति। कोपी रौद्रेण अर्जुनः गच्छति यक्षेण सह। कथा अत्यन्तं गम्भीरतया गच्छति। इतः सन्निवेशः चतुर्थसर्गे, एतावत्पर्यन्तं त्रयः सर्गाः समाप्ताः। चतुर्थसर्गे अर्जुनः यक्षेण सह अरण्ये गच्छति। तत्र शरदृतुः ततः सकूजत्कलहं समेखलां सपाकसस्याहितपाण्डुतागुणाम् उपाससादोपजनं जनप्रियप्रियामिवासादितयौवनां भुवम्। एतादृश भूमिं प्राप्तवान् इति तत्र वर्णनं करोति। शरत्कालेन युक्ता भूमिः, वातावरणम् अत्यन्तम् आह्लादकरमस्ति। शरदृतौ वातावरणं कथं भवति इति तत्र वर्णनं भवति। गच्छन् अर्जुनः तत्र गृहम् आगच्छति। गाः दृष्टवान्, बहुविधा जन्तून् दृष्टवान्, पशून् दृष्टवान्, ग्रामजनान् दृष्टवान्, ग्रामान् दृष्टवान्, नगराण्यपि अतीतवान्। एवं गच्छन् शरदृतुशोभां पश्यन् अर्जुनस्य मनःप्रियत्वं ज्ञात्वा यक्षः अपि शरदृतुशोभायाः वर्णनं करोति। एतस्मिन् सर्गे एव, चतुर्थसर्गे एव, उपारताः पश्चिमरात्रिगोचरात्
श्लोकस्य एकः भागः सिद्धान्तकौमुद्यां एतस्य चर्चा भवति। पश्चिमरात्रगोचराः इति वक्तव्यं वा पश्चिमरात्रिगोचराः इति वक्तव्यं वा इत्यादि चिन्तनं भवति। रात्रि इत्येव निश्चयं कुर्वन्ति। तादृशविषयः श्लोकः अपि अस्मिन् सर्गे अस्ति। एवं चतुर्थसर्गः अत्र समाप्तः भवति। गमनसमये अन्ते हिमवत्पर्वतः तेषां पुरतः दृश्यमानः भवति। तत्र चतुर्थसर्गः समाप्तः भवति। पञ्चमसर्गे हिमवत्पर्वतस्य औन्नत्यं 15 श्लोकेषु वदति भारविः। आरम्भे उक्तवान् प्रसन्नगम्भीरपदार्थस्य भाषा तादृशपदप्रयोगं करोति। अर्ध गौरवमपि पालयति। तस्य दर्शनम् अर्जुनः आश्चर्यम् अनुभूतवान्। दर्शनेन प्रथमपर्यायं हिमवत्पर्वतस्य दर्शनं कुर्वन् अस्ति। अतः अत्यन्तम् आश्चर्यम् अनुभूतवान्। तस्य आश्चर्यं वर्धयन् यक्षः इतोपि हिमवत्पर्वतस्य सौभाग्यं वर्णयति। तत्र एकं श्लोकं श्रीमल्लता भवनं लताः एव भवनम् ओषधयः प्रदीपाः शय्या नवानि हरिचन्दन अस्मिन् रतिस्रमनुदश्च सरोजवाताः स्मत्तुन्दिशन्निभ्यः। कानिचन दिनानि अत्र उषित्वा गच्छामः इति आगतवत्यः अमराङ्गनाः, किन्तु तासां पुनः गमनचिन्ता न भवति। सौख्यमत्र अस्ति इत्यादि शुभलक्षणयुक्तः हिमवत्पर्वतः इति वर्णयति। एवं गच्छन्तः सन्ति स्तः द्वौ अपि। तदभ्यन्तरे इन्द्रकीलाद्रिपर्वतः तेषां पुरतः अभवत्। तस्य विषये उक्तवान् क्षिपति यो नुवनं विततां बृहत्बृहतिकाम् इव रौचनिकीं रुचम् अयमनेक हिरण्मयकन्दरस्तव पितुर्दयितो जगतीधरः। तव पितुः दयितः अयं जगतीधरः। जगतीधरः महीधरः पर्वतः। अयं पिता इन्द्रस्य दयिता एष पर्वतः। अत्यन्त इष्टः पर्वतः एषः। अतः भवान् अत्रैव सायुधः आयुधेन सहितः उषित्वा तपः करोतु। आयुधत्वा मा करोतु इति सूचनां दत्त्वा यथा मुनिः उक्तवान् तथा तपः करोतु इत्यादिम् उक्त्वा गतवान् यक्षः। ततः अत्रैव पञ्चमसर्गे एव वर्णनसमये चक्रवातेन नीयते आतपत्र इव दृश्यते इत्यादि श्लोकः अपि अत्रैव उक्तः इत्यादि श्लोकः। अनन्तरं षष्ठे सर्गे अर्जुनः गिरिसमीपं गतवान्। तत्र प्रशान्तवातावरणमस्ति। तपः करोमि इति प्रशान्तमनस्कः तपसः आरम्भं कृतवान्। अचिरे एव अत्यन्तवेगेन तपःफलं प्राप्नुवन् अस्ति सः। तदा तत्रत्याः जनाः इन्द्रं प्रति धावित्वा इन्द्रं प्रति उक्तवन्तः कश्चन सायुधः तपः कुर्वन् अस्ति, भवान् तस्य विषयं पश्यतु इति। इन्द्रः सः स्वपुत्रः इत्यादिकं सर्वं जानाति, तथापि तेषां पुरतः एव ये गतवन्तः तेषां पुरतः एव अमराङ्गनाः अप्सरसः आहूय भवत्यः तत्र गत्वा तस्य तपोभङ्गं कुर्वन्तु इत्यादिकम् आदिष्टवान्। ताः आनन्देन गतवत्यः गन्धर्वैः सह। गन्धर्वाः तेषां तैः सह गतवत्यः। एतावत्पर्यन्तं षष्ठसर्गः तत्र समाप्तः भवति। सप्तमे सर्गे विमानेन गच्छन्ति। विमानं तु सूर्यमण्डलात् उपरितनमार्गेण गतम्। अप्सरसः सूर्यमण्डलस्य अधः प्रायः गच्छामः इति पूर्वं चिन्तयित्वा आतपत्राणि आनीतवत्यः। इदानीम् आतपत्राणां व्यर्थता अभवत्। यतः उपरिष्टात् गतवत्यः विमानयानं भवति, अतः शीतमेव उष्णता भवति चेदपि शीतमेव भवति। गमनमार्गं वर्णयन् भारविः एवं वर्णयति। तासाम् आतपत्राणि व्यर्थ तथा तेषां गमनं भवति। एतस्मिन् सर्गे तासां गमनवर्णनं तेषां विलासवर्णनम् इत्यादिकं भवति। तस्य ते अप्सरसाणां सौन्दर्यवर्णनम् इत्यादिकं वर्णयति कविः।
एवं सप्तम अष्टम नवम एतत् सर्गत्रयमपि वर्णनमेव भवति। कथायां विषयः अधिकः न भवति, वर्णनमेव भवति। अप्सरसानां प्रयाणम्, अप्सरसां गन्धर्वाणां प्रयाणं, तेषां जलक्रीडाः, तेषां वनविहारं किञ्चित् उत्तममेव वर्णितवान्। इत्युक्ते कथायाः गमने एतद् वर्णनस्य आवश्यकता नास्ति, तथापि कवेः गौरवं वर्णनेनैव भवति। यत् दृश्यते, यत् गच्छति विषयः, कवित्वस्य लक्षणं न भवति। यत् न भवति तत् भावनया तस्य वर्णनं भवति, तत्रैव कवेः कवित्वं भवति, सृष्टिः भवति। अतः भारवेः उत्तमता विशिष्य विषयद्वयं, शब्दसौ गौरवमिति द्वयमस्ति। एतद्द्वयं पालयन् भारविः वर्णनं करोति, अत्यन्त अद्भुतवर्णनं करोति। यथा कस्तूरी गद्धः कथं भवति इत्युक्ते कश्चन वदति चेदपि यथा ज्ञातुं न शक्नुमः, तथा वयं वर्णयामश्चेदपि तस्य गौरवं वयं पठामः, अनुभवामश्चेदेव ज्ञातुं शक्यते। तादृशं वर्णयति सः सर्गत्रयेऽपि। ताः गन्धर्वैः सह इन्द्रकीलाद्रिं प्राप्तवत्यः। सूर्यास्तमयः अभवत्। अनन्तरं दशमसर्गे उषोदयः अभवत्। अर्जुनं ताः सर्वाः अप्सरसः विविधवर्णवेषान् धृतवत्यः। धृत्वा अर्जुनः तपः यत्र करोति तत्र गत्वा तस्य पुरतः बहुविधान् हावभावान् प्रदर्शितवत्यः। वातावरणमपि अत्यन्तं सुन्दरमस्ति, षड्ऋतुयुक्तमस्ति। युगपद्ऋतुगणस्य सन्निधानं वियति वने च यथा यथं वितेने। आकाशे भूमौ अपि षड्ऋतूनां समाहारः दृश्यते। अत्यन्त शृङ्गारोद्दीपक वातावरणमस्ति। शृङ्गारोद्दीपकं कस्य? अप्सरसां गन्धर्वाणाम्। अर्जुनस्य न। अर्जुनः जितेन्द्रियः, रौद्रमस्ति, तेषां तु शृङ्गारः अस्ति। परस्परविरुद्धरसौ न शक्यते। शृङ्गारः रौद्रे न गन्तुमेव न शक्नोति। अतः अर्जुनस्य चलनं नाभवत्। सायङ्कालाभ्यन्तरे ताः ज्ञातवत्यः अस्माकम् आगमनं विफलम् इति ज्ञात्वा ताः सर्वाः यथेच्छं गतवत्यः। एतावता दशमसर्गः समाप्तः भवति। एकादशसर्गे इन्द्रः मुनिवेशेण अर्जुनस्य आगत्य पृच्छति, भवान् कथमत्र सायुधः तपः करोति? यः तपः करोति सः साधारणः मोक्षार्थं तपः करोति। तस्य आयुधस्य आवश्यकता नास्ति। यः आयुधं धरति सः तपः न करोति। यः जयाकाङ्क्षी युद्धं करोति, तपः न करोति। किन्तु भवान् द्वयं धरति, परस्परविरुद्धं किमर्थम् एतत्? तस्य वचनानि सर्वाणि श्रुत्वा अर्जुनः तेषां वचनानां सौन्दर्यं वर्णयति। इन्द्रस्य भाषायाः सौन्दर्यं वर्णयित्वा तव भाषां प्रयुक्तवान् भवान् महोदय इत्यादिकम् उक्त्वा स्वस्य परिचयं करोति। अहम् एतादृश इत्यादि परिचयं कृत्वा अस्माभिः युद्धः करणीय एव, शत्रुनाशनम् अकृत्वा मोक्षः लभ्यते चेदपि व्यर्थः एव इत्यादि वदति अर्जुनः। अन्ते प्रतिज्ञाम् अपि वदति, अहम् इतः सफलः एव प्रतिगमिष्यामि। नगमूर्धनि एतस्य पर्वतस्य मूर्धनि अहम् अत्रैव विलीये, किन्तु अफलः तु न गच्छामि, निष्फलः तु न गच्छामि इति प्रतिज्ञां वदति। तदा इन्द्रः स्वस्य रूपं धृत्वा अत्यन्त आनन्देन, भवान् ईश्वरमधिकृत्य तपः करोतु, भवोद्भवाराधनमादिदेश, ईश्वरस्य तपः करोतु इति आदेशं दत्वा गच्छति। एवम् एकादशसर्गः समाप्तः। द्वादशसर्गे उपदेशमनुसृत्य अर्जुनः आहारादिकं सर्वं त्यक्त्वा शिवमुद्दिश्य तीक्ष्णं तपः करोति। तपसः तीक्ष्णता अचिरेणैव पर्वते व्याप्ता। तत्रत्याः मुनयः केचन देवाः सर्वे धावित्वा ईश्वरं प्रति एतत् आयुधधारी तपः करोति इति ईश्वर करोति इति सः वदति, बदरी तपोवन निवास निरतम् अवगातमन्यथा
धातुः उदयनिधने जगतां नरम् अंशम् आदिपुरुषस्य गाङ्गतम्। सः कः इति भवन्तः चिन्तयन्ति? आदिपुरुषस्य अंशः बदरीनिवासनिरतः अस्ति, तं जानाति। नारायणस्य अंशः एषः नरः, स एव अर्जुनः, स एव तपः कुर्वन् अस्ति तत्र। भवतु इदानीं युद्धं करोमि, भवन्तः पश्यन्तु इत्युक्त्वा तान् प्रेषितवान्। तेषां प्रति उक्तवान् च, मम समीपे मूकदानवः इति अस्मदीयः कश्चन अस्ति, सः तत्र गत्वा कोलाहलं करोति, अहं तम् अनुधावित्वा तत्र गच्छामि इत्यादिकम् उक्त्वा तान् प्रेषितवान्। अनन्तरं त्रयोदशदानवः वराहरूपेण तत्र आगच्छति। तत्र तपोवने नाशनं कुर्वन् अटति। तं दृष्ट्वा अर्जुनः चिन्त्यते, वराहः इव नास्ति इति चिन्तयित्वा सः वदति, तत्र कविः वदति, विमलं कलुषी भवति एव हितैषिणं रिपुं वा। यं कमपि आगतवन्तं वयं पश्यामः चेत् अस्माकं मनः विमलं निर्मलं भवति चेत् सः अस्माकं हितैषी। कदाचित् कलुषी भवति चेत् अस्माकं हृदयं, सः यः आगतः सः रिपुः इति ज्ञायते। तथा ज्ञात्वा अर्जुनः चापहस्तः बाणं सन्धाय तस्य उपरि प्रयोगं कृतवान्। तस्मिन्नेव समये ईश्वरः अपि ततः बाणस्य प्रयोगं कृतवान्। किरात ईश्वरः, सः बाणः वराहरूपिणः मूकदानवस्य शरीरे लग्नम् अभवत्, ततः भूमौ गत्वा भूमौ लीनम् अभवत्। इदानीम् ईश्वरस्य बाणः न दृश्यते। उपरि तदैव अर्जुनस्य बाणः तत्र लगितः, तत् दृश्यते। तत् स्वकीयं बाणं नेतुम् अर्जुनः तत्र गतवान्। तावदभ्यन्तरे कश्चन वनेचरः आगत्य, एषः बाणः अस्माकं किरातपतेः बाणः, अतः कृपया प्रतिददातु, अस्माकं कृते ददातु इति वदति। तदा अर्जुनः तस्य वचनानां प्रशंसां करोति। तत्रैव विविक्तवर्णाभरणा सुखश्रुतिः इत्यादि वदति। चतुर्दशसर्गस्य आरम्भः एषः। तदा उक्त्वा, बाणः तु ममैव, यत् भवान् वदति भवतः किरातपतिः सः कुत्र लीनः अभवत् इति न जानामि। तस्य समीपे बाणाः न सन्ति चेत्, सः इच्छति चेत् मम समीपम् आगत्य पृच्छतु, अहमेकं नूतनं बाणं तस्मै दातुं शक्नोमि। एषः बाणः तु ममैव इति उक्तवान्। साक्षात् गत्वा ईश्वरं प्रति तदेव उक्तवान्। ईश्वरः स्वप्रमथगणान् सर्वान् प्रेरितवान्, गच्छामः तत्र इति। प्रमथगणाः किमर्थं स्वयम् एकः गत्वा युद्धं कर्तुं न शक्नोति वा? महोदयानामपि संघवृत्तितां सहाय साध्याः प्रदिशन्ति सिद्धयः। कार्यसिद्धयः एकम् उपदेशं यच्छन्ति, यत्र कुत्रापि गच्छन्तु, महोदयाः भवन्तु, महावीरः भवतु, संघवृत्तितां प्राप्नोतु, समूहरूपेण गच्छन्तु, प्रयोजनं भवति इति संघटनविषये प्रशंसां कृतवान् भारविः। अतः सर्वे मिलित्वा प्रमथगणाः तत्र आगतवन्तः। प्रथमगणाः, अनन्तरम् ईश्वरः आगच्छति किरातरूपेण। तेषाम् आगमनेन अर्जुनस्य तथा मण्डलाकारेण आगत्य ईश्वरस्य अर्जुनस्य तेजः दृष्ट्वा, तस्य बाणपरम्परां दृष्ट्वा सर्वे नष्टचेतनाः भूमौ अपतन्। चतुर्दशसर्गस्य अन्ते सर्गतः आरभ्य 18 सर्गपर्यन्तं युद्धः प्रचलति। युद्धे अहम् आरम्भे उक्तवान्, बहुविध प्रयोगाणां परिचयं करोति कविः। सर्वत्र सर्वे कवयः एवमेव कृतवन्तः, एषः तथैव करोति। बहुविध प्रयोगान् करोति। तत्र अर्जुनस्य बाणपरम्परया नष्टचेतनाः स्म प्रमथाः। तान् दृष्ट्वा तेषां सेनानायकः चेति एकाक्षरश्लोकेन, द्व्यक्षरश्लोकेन, अन्यविधश्लोकैः
आगच्छन्तु प्रत्यागच्छन्तु इति अन्तः अनन्तरं शिवस्य अर्जुनस्य युद्धस्य आरम्भः अभवत्। यतः एते सर्वे युद्धं आसक्ताः इति ते ज्ञातवन्तः। अर्जुनः अपि चिन्तितवान्, अरे अशक्तानाम् उपरि अहं बाणप्रयोगं कृतवान्, अनावश्यकं सहानुभूति। अरे ते शत्रवः, तेषाम् उपरि सहानुभूतिः किमर्थं? महात्मनां लक्षणमेतत्। शत्रवः असमये तेषाम् उपरि सहानुभूतिं प्रदर्शयन्ति इति लक्षणं, महात्मनां लक्षणं। तथा 15 सर्गे अन्ते आरभ्य उक्तवान् अहं महायमकस्य प्रयोगं कृतवान्, तेन 15 सर्गाः समाप्ताः भवति। तत्र ईश्वरस्य अर्जुनस्य मध्ये युद्धं तीक्ष्णम् अभवत्, भयङ्करः अभवत्। 16 सर्गे किरातवेषस्य शङ्करस्य युद्धं दृष्ट्वा अर्जुनः अत्याश्चर्यम् अनुभवति। अरे एषः किरातः एतादृशयुद्धं करोति, बहुविधनैपुण्यं प्रदर्शयति, शोधनादीनां नैपुण्यादपि उत्तमं नैपुण्यम् एषः इत्यादिकं चिन्तयित्वा, एषः किरातः खलु, मन्त्रादिकं न जानाति, अतः अस्त्राणि प्रयोजनीयानि चिन्तयित्वा प्रस्वापनामास्त्रं प्रारम्भे प्रयुक्तवान्। प्रस्वापनामास्त्रेण सर्वे मूर्छिताः अभवन्, यतः सर्वत्र तमः व्याप्तम्। ईश्वरः यद्यपि किरातरूपेण अस्ति तथापि ईश्वरः खलु, अतः तृतीयनेत्रम् उद्घाट्य ज्वालाः प्रसारित प्रकाशमानः अभवत्। तदा अर्जुनः नागास्त्रप्रयोगं कृतवान्, ईश्वरः गारुडास्त्रं प्रयुक्तवान्। नागास्त्रस्य वैफल्यं दृष्ट्वा अर्जुनः आग्नेयास्त्रं प्रयुक्तवान्, ईश्वरः वारुणास्त्रं प्रयुक्तवान्। एवम् अस्त्रयुद्धम् अभवत्, अस्त्राणि सर्वाणि विफलानि। तदा अर्जुनः चिन्तितवान्, नैव, बाणयुद्धमेव उत्तमं, बाणयुद्धमेव करोमि इति निश्चितवान्। 16 सर्गान्तः अर्जुनस्य शिवस्य मध्ये युद्धं भवति, महद्युद्धं भवति, किन्तु अर्जुनस्य बाणाः, सर्वे बाणाः विफलाः भवन्ति। ईश्वरस्य बाणाः सर्वे सफलाः भवन्ति। बाणाः अर्जुनस्य हस्ते चापः अस्ति, चापेन ताडितवान् ईश्वरं, चापः तस्मिन् लीनः अभवत्। खड्गं स्वीकृत्य ताडयितुं प्रवृत्तः, तदपि तस्मिन् लीनम् अभवत्, तदपि नष्टम् अभवत्, नाशितवान्। तदा मम बाणाः सर्वाः नष्टाः अभवन्, मम शक्ति